तेजसे चक्रराजः उग्रम् पश्याक्षमुद्यद्भृकुटि समकुटम् कुण्डलिस्पष्टदंष्ट्रम् चण्डास्त्रैर्बाहुदण्डैर्लसदनलसमक्षौमलक्षोरुकाण्डम् प्रत्यालीडस्तपादम् प्रसिगतु भवताम् पालनव्यग्रमग्रे चक्रेशोकालकालेरितपटविकटाटोपलोपाय रूपम् चक्रम् कुन्दम् कृपाणम् परशुकुतमहावङ्कुशम् दण्डशक्ति शङ्खम् कोदण्डपाशौ हलमुशलगदा वज्रशूलांश्च हेतीन् दोर्भिः सव्यापसव्यैर्ददतुलबलस्तम्भितारातिदर्पैः व्यूहस्तेजोऽभिमानी नरकविदिगिनो जृम्भताम् सम्पदेवः पीतम् केशे रिपोरप्यसृजिरथपते संशितेऽप्युत्कटाक्षम् चन्द्राधक्कारियन्त्रे वपुषितदलने मण्डले च स्वराङ्कम् हस्ते वक्त्रे च हेतिस्तबगितमसमम् लोचने मोचने च स्तातस्तोकाय धाम्ने सुरवरपरिषत्सेवितम् दैवतम् वः